चत्वारि पञ्च षड् सप्त नव दश एकादश द्वादश इत्याद्यं गृहीत्वा ॐ सप्तदे अग्नेदमिषः सप्तजिह्वा सप्तऋषयः सप्तधाम प्रयामि सप्तहोत्रा सप्तधात्वा जजोति सप्तजोनि रावृणस्वा घृतेन स्वाहा अग्नये सप्तवदैदन्नमः ॐ गातवेदसे सुनवाम सोममराते जदो निदहाति वेदः सनः परिषदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपदाज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं बालजानव्यो अस्मान् स्वस्तिभिरपि दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवादो गाजतनजाजशंयोः विश्वानि नो दुर्गः जातवेदस्सिंहन्ननामादिविजादिवर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविदातनूनां मृदनाजितकोदहमानमुग्रमग्निगोः वेम परमात्सधस्थादु तनः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोऽधिगमेद्यो अध्वरेषु दनाच्चहोदानव्यस्तु शक्ति स्वाञ्झाग्नेतनवं विप्रजस्वा स्वभ्यं दशोभगमानदस्वा गोभिर्जुष्टमयुजो निषिक्तं दवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीन् लोकैहमादयन्तां कात्याजनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गः प्रचोदयात् पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति जुहोति वसोर्मेधारां धृतिर्वा एधाहु जले घटस्य वा एन मेधाधारामुष्मिन् लोके बिम्बमानोपतिष्ठत आद्येन जुहोति तेजो वा आद्यं तेजो वसोद्धारा तेजसैवास्मै तेजो वरुन्धे कामा वै वसोद्धारा कामानेवावरुन्धे यं कामचेत प्राणानस्यान्नाद्यं